श्रीमहाकालैस्तोत्रं दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुम् भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टम् कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलस्वरूपिणे नियते प्राप्तदेहाय तत्त्वरूपाय ते नमः नमः नमाह परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमस्तुते ओम नमः परमेशाय परतत्वार्थ दर्शिने वियन्मायाद्यधीसाय देवचित्राय त्रिलोके no संभवे त्रिलोकेसाय गूढाय सूक्ष्ममाया व्यक्त रूपिणे पराकाष्ठादि रूपाय पराय संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालम् कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परमलस्वरूपिणे नियते तत्त्वरूपाय ते नमः नमः नमाह परमरूपाय परमार्थैकरूपिणे वियन्माय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय पर तत्वार्थ दर्शिने वियन् मायाद्यधीसाय देवचित्राय संभवे त्रिलोकेसाय गूढाय सूक्ष्म माया व्यक्त रूपिणे पराकाष्ठादि रूपाय पराय संभवे नमः ओम नमः कालिकांकाय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय श्रेष्ठिसंहारकारिणे नमः स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय संभवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलसुरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय देवी चेत्राय त्रिलोकेसाय त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत् परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्ति त्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासम् चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलसुरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्माया स्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिने वियन्मायाद्याधीशाय देवीचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषे तुभ्यम् त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निशमानभासं चतुर्भुजं कालिकयोपजुष्टम् कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः नमाह परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोस्तुते ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिने वियन्मायाद्यधीशाय देवीचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्दस्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालम् कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः नमाह परमरूपाय परमार्थैकरूपिणे वियन्माय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय पर तत्वार्थ दर्शिने वियन मायाद्यधीसाय संभवे त्रिलोकेसाय गूढाय सूक्ष्म माया व्यक्त पराकाष्ठादि रूपाय पराय संभवे नमः ओम नमः कालिकांकाय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय श्रेष्ठिसंहारकारिणे नमः स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलसुरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय देवीचेत्राय संभवे, त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलसुरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्माया भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिने वियन्मायाध्याधीशाय देवीचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभायते ते च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परा स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमम् तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासम् चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलसुरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्माया स्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिने वियन्मायाध्यधीशाय देवीचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माया व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः महा परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने तुभ्यम् त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालं कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टम् कपलखट्टवाङ्गबराभयाढ्य करं महाकालमनन्तमीणे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः नमाह परमरूपाय परमार्थैकरूपिणे वियन्मायास्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्यधीशाय देविचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय संभवे, संभवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये दृष्ट्वा देवं महाकालम् कालिकाङ्गं महाप्रभुं भार्गवः पतितो भूमौ दण्डवत्सुरपूजिते भार्गव उवाच कल्यन्तकालाग्निसमानभासं चतुर्भुजं कालिकयोपजुष्टं कपलखट्वाङ्गवराभयाढ्य करम महाकालमनन्तमीणे नमः परमरूपाय परामलस्वरूपिणे नियतिप्राप्तदेहाय तत्त्वरूपाय ते नमः नमः परमरूपाय परमार्थैकरूपिणे वियन्माय स्वरूपाय भैरवाय नमोऽस्तु ते ॐ नमः परमेशाय परतत्त्वार्थदर्शिणे वियन्मायाद्याधीशाय देविचैत्राय सम्भवे त्रिलोकेशाय गूढाय सूक्ष्माय व्यक्तरूपिणे पराकाष्ठादिरूपाय पराय सम्भवे नमः ॐ नमः कालिकाङ्काय कालाञ्जननिभाय ते जगत्संहारकर्त्रे च महाकालाय ते नमः नम उग्राय देवाय भीमाय भयदायिने महाभयविनाशाय सृष्टिसंहारकारिणे नमः परापरानन्द स्वरूपाय महात्मने परप्रकाशरूपाय प्रकाशानां प्रकाशिने ॐ नमो ध्यानगम्याय योगिहृत्पद्मवासिने वेदतन्त्रार्थगम्याय वेदतन्त्रार्थदर्शिने वेदागमपरामर्श परमानन्ददायिने तन्त्रवेदान्तवेद्याय सम्भवे विभवे नमः धिया प्रचोदकं यत्तु परमं ज्योतिरुत्तमं तत्प्रेरकाय देवाय परमज्योतिषे नमः गुणाश्रयाय देवाय निर्गुणाय कपर्दिने अतिस्थूलाय देवाय ह्यतिसूक्ष्माय ते नमः त्रिगुणाय त्रयधीशाय शक्तित्रितयशालिने नमस्त्रिज्योतिषेतुभ्यं त्रयक्षाय च त्रिमूर्तये महाकालस्तोत्रं सम्पूर्णम् प्रिय दर्शकों सावन के महीने में और शनिवार के दिन भगवान भूत भावन महाकालेश्वर महादेव का यह स्तोत्र पाठ श्रवण करने से सभी प्रकार के संकट दूर हो जाते हैं आप इसका पाठ अवश्य श्रवण करें यदि हमारे चैनल में नए हैं तो चैनल को भी सब्सक्राइब करें शेयर करें लाइक करें हर हर महादेव जय श्री महाकाल